శ్రీ గోమాత్రే నమః. శ్రీ గోమాత్రే నమః. अद्य वासरपञ्चाङ्गम् आङ्ग्लेयसंवत्सरप्रकारेण जून् मासे बुधवासरे तृतीयदिनाङ्कः 2026तमे वर्षे सनातनपञ्चाङ्गप्रकारेण श्री पराभवनामसंवत्सरे उत्तरायणे ग्रीष्मऋतु अधिकज्येष्ठमासे कृष्णपक्षे सौम्यवासरे तदीयातिथौ पूर्वाषाढनक्षत्रे अद्य गणपति सहोदरस्य नामस्मरणमुत्तमं. तस्य देवस्य प्रीत्यर्थम् अहम् एकं श्लोकं पठामि. श्रीकार्तिकेया करुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदृष्टचित्तं भक्त्या तु ममावकलाधरकान्तिकान्त्या वल्लीशनाथ मम देहि करावलम्बम्. सर्वेषामपि शिवानुग्रहप्राप्तिरस्तु. शुभमस्तु. तदास्तु.